ചിങ്ങപ്പെൺകുടി സന്ധ്യാദീപം കൊളുത്തി മലയാളികളുടെ ആഘോഷങ്ങൾക്ക് തുടക്കം കുറിക്കുകയാണ് ഓണമെത്താറായി സന്ധ്യാനാമത്തിലൂടെ ഈ ആഘോഷകാലം നമുക്ക് ഭക്തി സാന്ദ്രമാക്കാം നാരായണം പത്മഭുവം വസിഷ്ടം शुकं गौडपदम् महान्दम् गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यं तन्त्रोडकं वार्तिककारमन्यान् अस्मत् गुरुन् सन्दतं मानतोस्मि श्रीशङ्कराचार्यमधास्य पद्मपातं च हस्तामलकं च शिष्यं तं त्रोडकं वार्तिककारमन्यान् अस्मद्गुरुन् नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदम् महान्तम् गोविन्दयोगीन्द्रमधास्य शिष्यम् श्रीशङ्कराचार्यमधास्य पद्मपादं च हस्तामलकं च शिष्यं तं त्रोडकं वार्तिककारमन्यान् अस्मत् गुरुं सन्ततं मानतोऽस्मि गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुः साक्षात् पर ब्रह्म तस्मै श्रीगुरवे मम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया अज्ञा मिरान्धस्य ज्ञानाञ्जनशालाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति ब्रह्मानन्दम् परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकम् नित्यं विमलमचलं सर्वधी भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरुसाक्षात्पर परब्रह्म तस्मै श्रीगुरु